ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अभिनवापाठावल्यां त्रयोविंशः पाठः। त्रयोविंशः अकारान्तः पुल्लिङ्गः त्रयोविंशशब्दः प्रथमाविभक्तिः एकवचनं। पाठः अकारान्तः पुल्लिङ्गः पाठशब्दः प्रथमाविभक्तिः एकवचनं। त्रयोविंशः विशेषणं पाठः विशेष्यः। त्रयः च विंशतिश्च त्रयोविंशतिः त्रयोविंशतेः पूर्णः त्रयोविंशः। 23वां पाठ। उष्ट्रः उष्ट्रः अकारान्तः पुल्लिङ्गः उष्ट्रशब्दः प्रथमाविभक्तिः एकवचनं। ऊँट। अहो तुङ्गः एषः पशुः। अहो अव्ययः तुङ्गः अकारान्तः पुल्लिङ्गः तुङ्गशब्दः प्रथमाविभक्तिः एकवचनं। एषः सर्वनामपुल्लिङ्ग एतत् शब्दः प्रथमाविभक्तिः एकवचनं। पशुः उकारान्तः पुल्लिङ्गः पशुशब्दः प्रथमाविभक्तिः एकवचनं। तुङ्गः एषः विशेषणे पशुः विशेष्यः। ओहो यह पशु ऊंचा है। उष्ट्रः गजवत् तुङ्गः न तु तादृशः स्थूलः। उष्ट्रः अकारान्तः पुल्लिङ्गः उष्ट्रशब्दः प्रथमाविभक्तिः एकवचनं। गजवत् अव्ययः तुङ्गः अकारान्तः पुल्लिङ्गः तुङ्गशब्दः प्रथमाविभक्तिः एकवचनं। न अव्ययः तु अव्ययः तादृशः अकारान्तः पुल्लिङ्गः तादृशशब्दः प्रथमाविभक्तिः एकवचनं। स्थूलः अकारान्तः पुल्लिङ्गः स्थूलशब्दः प्रथमाविभक्तिः एकवचनं। तुङ्गः तादृशः स्थूलः विशेषणानि उष्ट्रः विशेष्यः। गज इव गजवत् गज इव गजवत्। ऊँट हाथी के समान ऊंचा उस जैसा मोटा नहीं। उष्ट्रस्य वर्णः धूसरः वर्तते। उष्ट्रस्य अकारान्तः पुल्लिङ्गः उष्ट्रशब्दः षष्ठीविभक्तिः एकवचनं। वर्णः अकारान्तः पुल्लिङ्गः वर्णशब्दः प्रथमाविभक्तिः एकवचनं। धूसरः अकारान्तः पुल्लिङ्गः धूसरशब्दः प्रथमाविभक्तिः एकवचनं। वर्तते वृतुवर्तने धातुः लट्लकार प्रथमपुरुषः एकवचनं। धूसरः विशेषणं वर्णः विशेष्यः। ऊँट का भूरा रंग है। चत्वारः अस्य पादाः दीर्घाः। चत्वारः संख्यावाची चतुर्शब्दः प्रथमाविभक्तिः बहुवचनम्। अस्य सर्वनामपुल्लिङ्ग इदं शब्दः षष्ठीविभक्तिः एकवचनं। पादाः अकारान्तः पुल्लिङ्गः पादशब्दः प्रथमाविभक्तिः बहुवचनं। दीर्घाः अकारान्तः पुल्लिङ्गः दीर्घशब्दः प्रथमाविभक्तिः बहुवचनं। चत्वारः पादाः चत्वारः दीर्घाः विशेषणे पादाः विशेष्यः। इसके चार पैर लंबे। ग्रीवापि दीर्घा। ग्रीवा आकारान्तः स्त्रीलिङ्गः ग्रीवा शब्दः प्रथमाविभक्तिः एकवचनम्। अपि अव्ययः। दीर्घा आकारान्तः स्त्रीलिङ्गः दीर्घा शब्दः प्रथमाविभक्तिः एकवचनं। दीर्घा विशेषणं ग्रीवा विशेष्यः। गर्दन भी लंबी। गजस्य ग्रीवा ह्रस्वा विपुला च विद्यते। गजस्य अकारान्तः नपुंसकलिङ्ग अकारान्तः पुल्लिङ्गः गजशब्दः षष्ठीविभक्तिः एकवचनं। ग्रीवा आकारान्तः स्त्रीलिङ्गः ग्रीवा शब्दः प्रथमाविभक्तिः एकवचनं। ह्रस्वा आकारान्तः स्त्रीलिङ्गः ह्रस्वा शब्दः प्रथमाविभक्तिः एकवचनं। विपुला आकारान्तः स्त्रीलिङ्गः विपुला शब्दः प्रथमाविभक्तिः एकवचनं। च अव्ययः। विद्यते विदसत्तायां धातुः लट्लकार प्रथमपुरुषः एकवचनं। ह्रस्वा विपुला विशेषणे ग्रीवा विशेष्यः। हाथी की गर्दन छोटी और चौड़ी है। तस्मात् तस्य शुण्डा दीर्घा। तस्मात् सर्वनाम नपुंसकलिङ्ग तत्शब्दः पंचमी विभक्तिः एकवचनं। तस्य सर्वनाम पुल्लिङ्ग तत्शब्दः षष्ठी विभक्तिः एकवचनं। शुण्डा आकारान्तः स्त्रीलिङ्गः शुण्डा शब्दः प्रथमा विभक्तिः एकवचनं। दीर्घा आकारान्तः स्त्रीलिङ्गः दीर्घा शब्दः प्रथमा विभक्तिः एकवचनं। दीर्घा विशेषणं शुण्डा विशेष्यः। उसीलिए उसका सूंड लंबा। उष्ट्रस्य शुण्डा नास्ति।
उष्ट्रस्य अकारान्तः पुल्लिङ्गः उष्ट्रशब्दः षष्ठीविभक्तिः एकवचनं शुण्डा आकारान्तः स्त्रीलिङ्गः शुण्डाशब्दः प्रथमाविभक्तिः एकवचनं न अव्ययः अस्ति असभुवि धातुः लट् लकार प्रथमपुरुषः एकवचनम्। ऊँट का सूंड नहीं है। तस्मात् अस्य ग्रीवा दीर्घा कृशा च। तस्मात् सर्वनाम नपुंसकलिंग तत्शब्दः पंचमी विभक्तिः एकवचनम् अस्य सर्वनाम पुल्लिंग इदं शब्दः षष्ठी विभक्तिः एकवचनं ग्रीवा आकारान्तः स्त्रीलिंगः ग्रीवा शब्दः प्रथमा विभक्तिः एकवचनं दीर्घा आकारान्तः स्त्रीलिंगः दीर्घा शब्दः प्रथमा विभक्तिः एकवचनं कृशा आकारान्तः स्त्रीलिंगः कृशा शब्दः प्रथमा विभक्तिः एकवचनं च अव्ययः। दीर्घा कृशा विशेषणे ग्रीवा विशेष्यः। उसलिए इसका गर्दन लंबा और पतला है। उष्ट्रस्य मुखम विरूपम। उष्ट्रस्य अकारान्तः पुल्लिङ्गः उष्ट्रशब्दः षष्ठी विभक्तिः एकवचनं मुखम अकारान्तः नपुंसकलिंग मुखशब्दः प्रथमा विभक्तिः एकवचनं विरूपम अकारान्तः नपुंसकलिंग विरूपशब्दः प्रथमा विभक्तिः एकवचनं। विरूपम विशेषणं मुखम विशेष्यः। विगतं रूपम यस्मात् तत् विरूपम। ऊँट का मुख कुरूप है। ओष्ठौ विपुलौ अधः लुठतः। ओष्ठौ अकारान्तः पुल्लिङ्गः ओष्ठशब्दः प्रथमा विभक्तिः द्विवचनं विपुलौ अकारान्तः पुल्लिङ्गः विपुलशब्दः प्रथमा विभक्तिः द्विवचनम् अधः अव्ययः लुठतः लुठविलोडने धातुः लुठ संश्लेषणे धातुः लट् लकार प्रथमपुरुषः द्विवचनं। विपुलौ विशेषणम् ओष्ठौ विशेष्यः। चौड़े होठ नीचे लटक रहे हैं। नासापुटे आयते कर्णौ च ह्रस्वौ। नासापुटे अकारान्तः नपुंसकलिंग नासापुट शब्दः प्रथमा विभक्तिः द्विवचनम् आयते अकारान्तः नपुंसकलिंग आयत शब्दः प्रथमा विभक्तिः द्विवचनं कर्णौ अकारान्तः पुल्लिङ्गः कर्णशब्दः प्रथमा विभक्तिः एकवचनं च अव्ययः ह्रस्वौ अकारान्तः पुल्लिङ्गः ह्रस्वशब्दः प्रथमा विभक्तिः द्विवचनं। नासायाः पुटं नासापुटं ते नासापुटे। आयते विशेषणं नासापुटे विशेष्यः। ह्रस्वौ विशेषणं कर्णौ विशेष्यः। नाक के छिद्र चौड़े और कान छोटे। अस्य पृष्ठे बृहन् मांसपिण्डः वर्तते। अस्य सर्वनाम पुल्लिंग इदं शब्दः षष्ठी विभक्तिः एकवचनं पृष्ठे अकारान्तः नपुंसकलिंग पृष्ठशब्दः सप्तमी विभक्तिः एकवचनं बृहन् तकारान्तः पुल्लिङ्गः बृहत् शब्दः प्रथमा विभक्तिः एकवचनं मांसपिण्डः अकारान्तः पुल्लिङ्गः मांसपिण्डशब्दः प्रथमा विभक्तिः एकवचनं वर्तते वृत्तिवर्तने धातुः लट् लकार प्रथमपुरुषः एकवचनं। बृहन् विशेषणं मांसपिण्डः विशेष्यः। इसकी पीठ पर बड़ा मांस का पिंड है। उष्ट्रः तृणानि पर्णानि च खादति। उष्ट्रः अकारान्तः पुल्लिङ्गः उष्ट्रशब्दः प्रथमा विभक्तिः एकवचनं तृणानि अकारान्तः नपुंसकलिंग तृणशब्दः द्वितीया विभक्तिः बहुवचनं पर्णानि अकारान्तः नपुंसकलिंग पर्णशब्दः द्वितीया विभक्तिः बहुवचनं च अव्ययः खादति खाद्रिभक्षणे धातुः लट् लकार प्रथमपुरुषः एकवचनं। ऊँट घास और पत्तों को खाता है। मार्गेण यदा सः गच्छति तदा भक्षयति पार्श्वस्थानां वृक्षाणां पर्णानि। यदा मार्गेण अकारान्तः पुल्लिङ्गः मार्गशब्दः तृतीया विभक्तिः एकवचनं यदा अव्ययः सः सर्वनाम पुल्लिङ्ग तत्शब्दः प्रथमा विभक्तिः एकवचनं गच्छति गम्लरि गतौ धातुः लट् लकार प्रथमपुरुषः एकवचनं तदा अव्ययः भक्षयति भक्ष अदने धातुः लट् लकार प्रथमपुरुषः एकवचनं पार्श्वस्थानाम् अकारान्तः पुल्लिङ्गः पार्श्वस्थ शब्दः षष्ठी विभक्तिः बहुवचनं वृक्षाणाम् अकारान्तः पुल्लिङ्गः वृक्षशब्दः षष्ठी विभक्तिः बहुवचनं पर्णानि अकारान्तः नपुंसकलिंग पर्णशब्दः द्वितीया विभक्तिः बहुवचनं। पार्श्वे तिष्ठति पार्श्वस्थः तेषां पार्श्वस्थानाम्।
वह जब मार्ग से जाता है तब पास में स्थित वृक्षों के पत्तों को खाता है। पिबति च प्रभूतं जलं सकृदेव। पिबति पापाने धातुः लट्लकार प्रथमपुरुषः एकवचनं च अव्ययः प्रभूतम् अकारान्तः नपुंसकलिङ्गः प्रभूत शब्दः द्वितीया विभक्तिः एकवचनं। जलम अकारान्तः नपुंसकलिङ्गः जलशब्दः प्रथमा विभक्तिः एकवचनं। सकृत् अव्ययः एव अव्ययः। और एक बार में ही बहुत सारा जल पीता है। उष्ट्रः अतीव सौम्यः पशुः। उष्ट्रः अकारान्तः पुल्लिङ्गः उष्ट्र शब्दः प्रथमा विभक्तिः एकवचनम्। अतीव अव्ययः सौम्यः अकारान्तः पुल्लिङ्गः सौम्य शब्दः प्रथमा विभक्तिः एकवचनं। पशुः उकारान्तः पुल्लिङ्गः पशु शब्दः प्रथमा विभक्तिः एकवचनं। सौम्यः पशुः विशेषणे उष्ट्रः विशेष्यः। ऊंट बहुत ही सौम्य पशु है। उपयुक्तः च बालुकामये प्रदेशे। उपयुक्तः अकारान्तः पुल्लिङ्गः उपयुक्त शब्दः प्रथमा विभक्तिः एकवचनं। च अव्ययः बालुकामये अकारान्तः पुल्लिङ्गः बालुकामय शब्दः सप्तमी विभक्तिः एकवचनं। प्रदेशे अकारान्तः पुल्लिङ्गः प्रदेश शब्दः सप्तमी विभक्तिः एकवचनं। और रेतीले युक्त प्रदेश में उपयुक्त है। तत्र ये जनाः पर्यटन्ति तेषां न किमपि अन्यद्वाहनं वर्तते। तत्र अव्ययः ये सर्वनाम पुल्लिङ्ग यत् शब्दः प्रथमा विभक्तिः बहुवचनं। जनाः अकारान्तः पुल्लिङ्गः जनशब्दः प्रथमा विभक्तिः बहुवचनं। पर्यटन्ति परिपूर्वक अटगतौ धातुः लट्लकार प्रथमपुरुषः बहुवचनं। तेषां सर्वनाम पुल्लिंग तत्शब्दः षष्ठी विभक्तिः बहुवचनं। न अव्ययः किम सर्वनाम नपुंसकलिंग किम शब्दः प्रथमा विभक्तिः एकवचनम्। अपि अव्ययः अन्यत् सर्वनाम नपुंसकलिंग अन्यत् शब्दः प्रथमा विभक्तिः एकवचनं। वाहनम् अकारान्तः नपुंसकलिंग वाहन शब्दः प्रथमा विभक्तिः एकवचनं। वर्तते ऋतुवर्तने धातुः लट्लकार प्रथमपुरुषः एकवचनं। वहाँ जो लोग घूमते हैं उनका कोई भी दूसरा वाहन नहीं है। उष्ट्रः एव भवति तेषां वाहनम्। उष्ट्रः अकारान्तः पुल्लिङ्गः उष्ट्र शब्दः प्रथमा विभक्तिः एकवचनम्। एव अव्ययः भवति भूसत्तायां धातुः लट्लकार प्रथमपुरुषः एकवचनं। तेषां सर्वनाम पुल्लिङ्ग तत्शब्दः षष्ठी विभक्तिः बहुवचनं। वाहनम् अकारान्तः नपुंसकलिङ्ग वाहन शब्दः प्रथमा विभक्तिः एकवचनं। ऊँट ही उनका वाहन है। वणिजः पण्यानि द्रव्याणि उष्ट्रस्य पृष्ठे स्थापयन्ति वालुका प्रदेशं च उल्लङ्घयन्ति तस्य साहाय्येन। वणिजः जकारान्तः पुल्लिङ्गः वणिज् शब्दः प्रथमा विभक्तिः बहुवचनं। पण्यानि अकारान्तः नपुंसकलिङ्ग पण्य शब्दः द्वितीया विभक्तिः बहुवचनं। द्रव्याणि अकारान्तः नपुंसकलिङ्ग द्रव्य शब्दः द्वितीया विभक्तिः बहुवचनं। उष्ट्रस्य अकारान्तः पुल्लिङ्गः उष्ट्र शब्दः षष्ठी विभक्तिः एकवचनं। पृष्ठे अकारान्तः नपुंसकलिङ्ग पृष्ठ शब्दः सप्तमी विभक्तिः एकवचनं। स्थापयन्ति स्थापि धातुः लट्लकार प्रथमपुरुषः बहुवचनं। बालुका प्रदेशम् अकारान्तः पुल्लिङ्गः बालुका प्रदेश शब्दः द्वितीया विभक्तिः एकवचनं। च अव्ययः उल्लङ्घयन्ति। उत्पूर्वक लघि अवस्रंसने धातुः लट्लकार प्रथमपुरुषः बहुवचनं। तस्य सर्वनाम पुल्लिङ्ग तत्शब्दः षष्ठी विभक्तिः एकवचनं। साहाय्येन अकारान्तः पुल्लिङ्गः साहाय्य शब्दः अकारान्तः नपुंसकलिङ्ग साहाय्य शब्दः तृतीया विभक्तिः एकवचनं। पण्यानि विशेषणं द्रव्याणि विशेष्यः। व्यापारी बेचने योग्य वस्तुओं को ऊंट के पीठ पर रखते हैं और रेतीले प्रदेशों को उसकी सहायता से पार करते हैं।
तत्र जलम अतीव दुर्लभम, तत्र अव्ययः जलम अकारान्तः नपुंसकलिंग जलशब्दः प्रथमा विभक्तिः एकवचनम, अतीव अव्ययः दुर्लभम अकारान्तः नपुंसकलिंग दुर्लभ शब्दः प्रथमा विभक्तिः एकवचनम। दुर्लभम विशेषणम, जलम विशेष्यः। वहाँ जल दुर्लभ है, बहुत ही दुर्लभ है। वृक्षाः अपि विरलाः, वृक्षाः अकारान्तः पुल्लिङ्गः वृक्षशब्दः प्रथमा विभक्तिः बहुवचनम्, अपि अव्ययः विरलाः अकारान्तः पुल्लिङ्गः विरलशब्दः प्रथमा विभक्तिः बहुवचनम्। वृक्ष भी कम है। सर्वत्र शुष्काः बालुकाः एव प्रसृताः, सर्वत्र अव्ययः शुष्काः अकारान्तः पुल्लिङ्गः शुष्कशब्दः आकारान्तः स्त्रीलिङ्गः शुष्का शब्दः प्रथमा विभक्तिः बहुवचनं। बालुकाः आकारान्तः स्त्रीलिङ्गः बालुका शब्दः प्रथमा विभक्तिः बहुवचनम् एव अव्ययः प्रसृताः आकारान्तः स्त्रीलिङ्गः प्रसृता शब्दः प्रथमा विभक्तिः बहुवचनम्। शुष्काः विशेषणं, बालुकाः विशेष्यः, प्रसृताः विशेषणम्। सब जगह सूखे रेत के कण ही फैले हुए हैं। मध्याह्ने सूर्यस्यातपेन प्रतप्ताः भवन्ति बालुकाः वायुः च। मध्याह्ने अकारान्तः पुल्लिङ्गः मध्याह्न शब्दः सप्तमी विभक्तिः एकवचनं। सूर्यस्य अकारान्तः पुल्लिङ्गः सूर्यशब्दः षष्ठी विभक्तिः एकवचनम्। आतपेन अकारान्तः पुल्लिङ्गः आतपशब्दः तृतीया विभक्तिः एकवचनं। प्रतप्ताः अकारान्तः पुल्लिङ्गः प्रतप्तशब्दः प्रथमा विभक्तिः बहुवचनं। भवन्ति भूसत्तायां धातुः लट्लकार प्रथमपुरुषः बहुवचनं। बालुकाः आकारान्तः स्त्रीलिङ्गः बालुका शब्दः प्रथमा विभक्तिः बहुवचनं। वायुः उकारान्तः पुल्लिङ्गः वायुशब्दः प्रथमा विभक्तिः एकवचनं च अव्ययः। अह्नः मध्यम मध्याह्नः तस्मिन् मध्याह्ने। मध्याह्न में सूर्य के धूप से रेत के कण और वायु गर्म होते हैं। असह्या भवति सा प्रचंडा उष्णता। असह्या आकारान्तः स्त्रीलिङ्गः असह्या शब्दः प्रथमा विभक्तिः एकवचनं। भवति भूसत्तायां धातुः लट्लकार प्रथमपुरुषः एकवचनं। सा सर्वनाम स्त्रीलिङ्ग तत् शब्दः प्रथमा विभक्तिः एकवचनं। प्रचंडा आकारान्तः स्त्रीलिङ्गः प्रचंडा शब्दः प्रथमा विभक्तिः एकवचनं। उष्णता आकारान्तः स्त्रीलिङ्गः उष्णता शब्दः प्रथमा विभक्तिः एकवचनम्। असह्या प्रचंडा सा विशेषणानि, उष्णता विशेष्यः। वह प्रचंड उष्णता असहनीय होती है। तदा आश्रयते पथिकः उष्ट्रस्य छायां। तदा अव्ययः आश्रयते। आङ्पूर्वक श्री सेवायां धातुः लट्लकार प्रथमपुरुषः एकवचनं। पथिकः अकारान्तः पुल्लिङ्गः पथिकशब्दः प्रथमा विभक्तिः एकवचनं। उष्ट्रस्य अकारान्तः पुल्लिङ्गः उष्ट्रशब्दः षष्ठी विभक्तिः एकवचनं। छायाम् आकारान्तः स्त्रीलिङ्गः छाया शब्दः द्वितीया विभक्तिः एकवचनं। पथिक तब ऊँट की छाया का आश्रय लेता है। यदा सः तृषितः भवति तदा भिनत्ति उष्ट्रस्य उदरं, पिबति च तस्मात् जलम्। यदा अव्ययः सः सर्वनाम पुल्लिङ्ग तत् शब्दः प्रथमा विभक्तिः एकवचनं। तृषितः अकारान्तः पुल्लिङ्गः तृषित शब्दः प्रथमा विभक्तिः एकवचनं। भवति भूसत्तायां धातुः लट्लकार प्रथमपुरुषः एकवचनं। तदा अव्ययः भिनत्ति भिदिर्विदारणे धातुः लट्लकार प्रथमपुरुषः एकवचनम्। उष्ट्रस्य अकारान्तः पुल्लिङ्गः उष्ट्रशब्दः षष्ठी विभक्तिः एकवचनम्। उदरम् अकारान्तः नपुंसकलिङ्ग उदरशब्दः द्वितीया विभक्तिः एकवचनं। पिबति पापाने धातुः लट्लकार प्रथमपुरुषः एकवचनं च अव्ययः। तस्मात् सर्वनाम नपुंसकलिङ्ग तत् शब्दः पंचमी विभक्तिः एकवचनं। जलम् अकारान्तः नपुंसकलिङ्ग जलशब्दः द्वितीया विभक्तिः एकवचनं। जब वह प्यासा होता है तब ऊँट के पेट को चीरता है और उससे जल को पीता है। मरुस्थले कदाचित् झंझावातः प्रभवति। मरुस्थले अकारान्तः नपुंसकलिङ्ग मरुस्थल शब्दः
सप्तमी विभक्तिः एकवचनं कदाचित् अव्ययः झञ्झावातः अकारान्तः पुल्लिङ्गः झञ्झावातशब्दः प्रथमा विभक्तिः एकवचनं प्रभवति भूसत्तायां प्रपूर्वक भूसत्तायां धातुः लट् लकार प्रथमपुरुषः एकवचनं। कभी मरुस्थल में झंझावात उत्पन्न होता है। तेन उद्धूताः सिकताः पथिकान् पीडयन्ति। तेन सर्वनाम नपुंसकलिंग तत्शब्दः तृतीया विभक्तिः एकवचनं। उद्धूताः अकारान्तः पुल्लिङ्गः उद्धूतशब्दः प्रथमा विभक्तिः उद्धूताः आकारान्तः स्त्रीलिङ्गः उद्धूता शब्दः प्रथमा विभक्तिः बहुवचनं। सिकताः आकारान्तः स्त्रीलिङ्गः सिकता शब्दः प्रथमा विभक्तिः बहुवचनं। पथिकान् अकारान्तः पुल्लिङ्गः पथिकशब्दः द्वितीया विभक्तिः बहुवचनं। पीडयन्ति पीड अवगाहने धातुः लट् लकार प्रथमपुरुषः बहुवचनं। उससे उठे हुए रेत के कण पथिकों को पीड़ित करते हैं। क्वचित विलुठन्ति सिकतामयाः उत्तुंगाः स्तंभाः। क्वचित अव्ययः विलुठन्ति विपूर्वक लुठ संश्लेषणे धातुः लट् लकार प्रथमपुरुषः बहुवचनं। सिकतामयाः अकारान्तः पुल्लिङ्गः सिकतामय शब्दः प्रथमा विभक्तिः बहुवचनं। उत्तुंगाः अकारान्तः पुल्लिङ्गः उत्तुङ्गशब्दः प्रथमा विभक्तिः बहुवचनं। स्तंभाः अकारान्तः पुल्लिङ्गः स्तंभशब्दः प्रथमा विभक्तिः बहुवचनं। सिकतामयाः उत्तुंगाः विशेषणे स्तंभाः विशेष्यः। कहीं रेतीले ऊंचे खंबे ऊंचे टीले घिरते हैं। तेषु निगूढ़ाः भवन्ति दैवहताः प्राणिनः। तेषु सर्वनाम पुल्लिंग तत्शब्दः सप्तमी विभक्तिः बहुवचनं। निगूढ़ाः अकारान्तः पुल्लिङ्गः निगूढशब्दः प्रथमा विभक्तिः बहुवचनं। भवन्ति भूसत्तायां धातुः लट् लकार प्रथमपुरुषः बहुवचनं। दैवहताः अकारान्तः पुल्लिङ्गः देवहतशब्दः प्रथमा विभक्तिः बहुवचनं। प्राणिनः नकारान्तः पुल्लिङ्गः प्राणिन् शब्दः प्रथमा विभक्तिः बहुवचनं। दुर्भाग्यशाली प्राणी उनमें ढक जाते हैं। एभिः प्रकारैः बहुभीषणं जायते मरुस्थलम्। एभिः सर्वनाम पुल्लिंग एतत् शब्दः तृतीया विभक्तिः बहुवचनं। प्रकारैः अकारान्तः पुल्लिङ्गः प्रकारशब्दः तृतीया विभक्तिः बहुवचनं। बहु अव्ययः भीषणम् अकारान्तः नपुंसकलिङ्गः भीषणशब्दः प्रथमा विभक्तिः एकवचनं। जायते जनी प्रादुर्भावे धातुः लट् लकार प्रथमपुरुषः एकवचनं। मरुस्थलम् अकारान्तः नपुंसकलिङ्गः मरुस्थलशब्दः प्रथमा विभक्तिः एकवचनं। इन प्रकारों से मरुस्थल बहुत भीषण होता है, भयंकर होता है। अस्मात् संकटात् दैवेन रक्षिताः ये निष्क्रामन्ति ते अन्यस्मिन् दिने मृगजलेन भवन्ति विमूढाः। अस्मात् सर्वनाम नपुंसकलिङ्ग इदं शब्दः पंचमी विभक्तिः एकवचनं। संकटात् अकारान्तः नपुंसकलिङ्ग संकटशब्दः पंचमी विभक्तिः एकवचनं। दैवेन अकारान्तः नपुंसकलिङ्ग देवशब्दः तृतीया विभक्तिः एकवचनं। रक्षिताः अकारान्तः पुल्लिङ्गः रक्षितशब्दः प्रथमा विभक्तिः बहुवचनं। ये सर्वनाम पुल्लिंग यत् शब्दः प्रथमा विभक्तिः बहुवचनं। निष्क्रामन्ति निस्पूर्वक क्रमोपादविक्षेपे धातुः लट् लकार प्रथमपुरुषः बहुवचनं। ते सर्वनाम पुल्लिंग तत् शब्दः प्रथमा विभक्तिः बहुवचनं। अन्यस्मिन् सर्वनाम नपुंसकलिंग अन्यत् शब्दः सप्तमी विभक्तिः एकवचनं। दिने अकारान्तः नपुंसकलिंग दिनशब्दः सप्तमी विभक्तिः एकवचनं। मृगजलेन अकारान्तः नपुंसकलिंग मृगजलशब्दः तृतीया विभक्तिः एकवचनं। भवन्ति भूसत्तायां धातुः लट् लकार प्रथमपुरुषः बहुवचनं। विमूढाः अकारान्तः पुल्लिङ्गः विमूढशब्दः प्रथमा विभक्तिः बहुवचनं। अस्मात् विशेषणं संकटात् विशेष्यः। अन्यस्मिन् विशेषणं दिने विशेष्यः। इस संकट से भाग्य से बचे हुए जो निकलते हैं वे दूसरे दिन मृग तृष्णा से मूर्ख बनते हैं। सूर्यस्य आतपेन तप्ताः वायोः तरंगाः इतस्ततः चलन्ति। सूर्यस्य अकारान्तः पुल्लिङ्गः सूर्यशब्दः षष्ठी विभक्तिः एकवचनं। आतपेन अकारान्तः पुल्लिङ्गः आतपशब्दः तृतीया विभक्तिः एकवचनं। तप्ताः अकारान्तः पुल्लिङ्गः तप्तशब्दः प्रथमा विभक्तिः बहुवचनं। वायोः उकारान्तः पुल्लिङ्गः वायुशब्दः षष्ठी विभक्तिः
एकवचनं तरङ्गाः अकारान्तः पुल्लिङ्गः तरङ्गशब्दः प्रथमा विभक्तिः बहुवचनं इतस्ततः अव्ययः चलन्ति चलगतौ धातुः लट् लकार प्रथमपुरुषः बहुवचनं सूर्य के आतप से गर्म हुए वायु के तरंग इधर उधर हिलते हैं। तान जलमिति मत्वा बहवः प्राणिनः धावन्ति तत्प्राप्तुम्। तान सर्वनाम पुल्लिंग तत्शब्दः द्वितीया विभक्तिः बहुवचनं जलम अकारान्तः नपुंसकलिंग जलशब्दः प्रथमा विभक्तिः एकवचनम् इति अव्ययः मत्वा। अव्ययः बहवः उकारान्तः सर्वनाम पुल्लिंग बहुशब्दः प्रथमा विभक्तिः बहुवचनं प्राणिनः नकारान्तः पुल्लिंगः प्राणिन् शब्दः प्रथमा विभक्तिः बहुवचनं धावन्ति धावु गतिशुद्ध्योः धातुः लट् लकार प्रथमपुरुषः बहुवचनं तत् सर्वनाम नपुंसकलिंग तत्शब्दः द्वितीया विभक्तिः एकवचनं प्राप्तुम् अव्ययः। उसको जल ऐसा मानकर बहुत सारे प्राणी उसको प्राप्त करने के लिए दौड़ते हैं। परम न कदापि लभन्ते जलम परम अव्ययः न अव्ययः कदा अव्ययः अपि अव्ययः लभन्ते दुर्लभश प्राप्तो धातुः लट् लकार प्रथमपुरुषः बहुवचनं जलम अकारान्तः नपुंसकलिंग जलशब्दः द्वितीया विभक्तिः एकवचनं। पर कभी जल को प्राप्त नहीं करते हैं। अहो कष्टमयं जीवितं मरुस्थले अहो अव्ययः कष्टमयम् अकारान्तः नपुंसकलिंग कष्टमय शब्दः प्रथमा विभक्तिः एकवचनं जीवितम् अकारान्तः नपुंसकलिंग जीवितशब्दः प्रथमा विभक्तिः एकवचनं मरुस्थले अकारान्तः नपुंसकलिंग मरुस्थलशब्दः सप्तमी विभक्तिः एकवचनं कष्टमयं विशेषणं जीवितं विशेष्यः। ओहो मरुस्थल में रेगिस्तान में जीवन कष्टमय है। तत्र उष्ट्रः एव जनानां सुशीलः सहायः विद्यते तत्र अव्ययः उष्ट्रः अकारान्तः पुल्लिंगः उष्ट्रशब्दः प्रथमा विभक्तिः एकवचनं एव अव्ययः जनानाम् अकारान्तः पुल्लिंगः जनशब्दः षष्ठी विभक्तिः बहुवचनं सुशीलः अकारान्तः पुल्लिंगः सुशीलशब्दः प्रथमा विभक्तिः एकवचनं सहायः अकारान्तः पुल्लिंगः सहायशब्दः प्रथमा विभक्तिः एकवचनं विद्यते विदसत्तायां धातुः लट् लकार प्रथमपुरुषः एकवचनं। सुशीलः सहायः विशेषणे उष्ट्रः विशेष्यः। वहाँ ऊँट ही लोगों का सुशील और सहायक होता है। परोपकाराय फलन्ति वृक्षाः परोपकाराय वहन्ति नद्यः परोपकाराय दुहन्ति गावः परोपकारार्थमसौ महाङ्गः। परोपकाराय अकारान्तः पुल्लिंगः परोपकारशब्दः चतुर्थी विभक्तिः एकवचनं फलन्ति फलनिष्पत्तौ धातुः लट् लकार प्रथमपुरुषः बहुवचनं वृक्षाः अकारान्तः पुल्लिंगः वृक्षशब्दः प्रथमा विभक्तिः बहुवचनं परोपकाराय अकारान्तः पुल्लिंगः परोपकारशब्दः चतुर्थी विभक्तिः एकवचनं वहन्ति वह प्रापणे धातुः लट् लकार प्रथमपुरुषः बहुवचनं नद्यः ईकारान्तः स्त्रीलिंगः नदी शब्दः प्रथमा विभक्तिः बहुवचनं परोपकाराय अकारान्तः पुल्लिंगः परोपकारशब्दः चतुर्थी विभक्तिः एकवचनं दुहन्ति दुह प्रपूरणे धातुः लट् लकार प्रथमपुरुषः बहुवचनं गावः ओकारान्तः स्त्रीलिंगः गो शब्दः प्रथमा विभक्तिः बहुवचनं परोपकारार्थम् अव्ययः असौ सर्वनाम पुल्लिंग अधः शब्दः प्रथमा विभक्तिः एकवचनं महाङ्गः अकारान्तः पुल्लिंगः महाङ्गशब्दः प्रथमा विभक्तिः एकवचनं। परेषाम् उपकारः परोपकारः तस्मै परोपकाराय। महन्ति अंगानि अस्य इति महाङ्गः। वृक्ष परोपकार के लिए फलते हैं। नदियाँ परोपकार के लिए बहती हैं। गाय परोपकार के लिए दूध देती हैं। वह ऊँट परोपकार के लिए है। इति त्रयोविंशः पाठः।